नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। तस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। तत्र गतकक्षायां ब्रह्मविदाप्नोति परम् इति वाक्यं यदारब्धमासीत् ब्राह्मणवाक्यं तत्र निर्ज्ञातयोर्हि सम्बन्धप्रयोजनयोः विद्याश्रवणग्रहणधारण अभ्यासार्थं प्रवर्तते इत्युक्त्वा तत्र आत्मविद्यायाः श्रवणे मनने तस्य ग्रहणे धारणे च अधिकारी प्रवर्तताम् इति मत्वा तादृश अधिकारिणः प्रवृत्तिजननार्थम् अत्र सम्बन्धप्रयोजनयोः आदौ कथनम् इति भाष्यकारेरुक्तम्। तथा च उच्यते सिद्धार्थं सिद्धसम्बन्धं श्रोतुं श्रोता प्रवर्तते शास्त्रादौ तेन वक्तव्यः सम्बन्धः सप्रयोजनः इति। अतः आदौ एव सम्बन्धप्रयोजनयोः ज्ञाने सति अधिकारी तज्जिज्ञासते अपि च श्रोतुं प्रवर्तते श्रुतस्य अर्थस्य ग्रहणधारणयोः समर्थो भवति एवमेव तन्मनुते पुनः मननं च कुरुते इति पूर्वमुक्तम्। अनन्तरं ब्रह्मवित् इत्यनेन ज्ञेयत्वेन वेद्यतया तत्र ब्रह्म प्रतिपादितमस्ति। तादृश ब्रह्मवेदनस्य प्रयोजनं किम् इति चेत् प्रयोजनमुक्तम् आप्नोति परम् इति। तर्हि परम् आप्नोति ब्रह्मवित् परम् इत्यत्र ब्रह्मविदित्यत्रापि ब्रह्म इति शब्दस्य ब्रीहिवृद्धौ इति धातुना निष्पन्नस्य अस्य शब्दस्य निरतिशयमहत्त्वम् अर्थः इत्युक्तम्। एवमेव अत्र परम् इत्यत्रापि उत्कृष्टतमम् इत्यर्थः। तर्हि अत्यन्तं महत् निरतिशयं महदित्येव अर्थः भवति यतः उभयत्रापि सङ्कोचकाभावात् निरतिशयत्वं स्वीक्रियते। तादृशं ब्रह्मज्ञानं तस्य फलं किं भवति इति चेत् ब्रह्मैव भवति। अर्थात् परमेव अन्यज्ञानेन अन्यद् न प्राप्यते। यथा घटज्ञानेन पटो न ज्ञायते घटज्ञानेन घट एव प्राप्यते। प्राप्यते नाम अत्र ज्ञानरूपेण प्राप्तिः। तथा च घटज्ञानेन यथा घटैव ज्ञायते न तु पटः पटज्ञानेन यथा पटैव ज्ञायते न तु घटः तद्वत् तत्तज्ज्ञानेन तस्य तस्यैव प्राप्तिः तद्वदत्र ब्रह्मज्ञानेन ब्रह्मस्वरूपप्राप्तिः एव अत्र उच्यते। तदेव प्रयोजनम् इत्यर्थः। अत एव इदं परमपुरुषार्थत्वेनापि कथ्यते। यतः अन्यत्र सर्वत्रापि क्रियाजन्यं यत् फलं भवति
तत्र प्राप्यम् अन्यद्वर्तते। आत्मभिन्नं किञ्चित् प्राप्यते, स्वस्वरूपभिन्नं किञ्चित् प्राप्यते। तत्र क्रियादिफलरूपेण स्वर्गादिरूपेण। स्वर्गः न मम स्वरूपम्, अपि च भिन्नमेव तत्। एवमेव कुलालस्य क्रियया घटरूपकुलालभिन्नं किञ्चित् प्राप्यते, तद्वदत्र नास्ति। क्रियायां तद्वद्भवति, तथा भवति स्वात्मभिन्नं किञ्चित् प्राप्यते इति। अतः तत्र त्रिपुटी भवति। कर्ता कर्म क्रिया इति त्रिपुटी। संसारावस्थायां सर्वदा इयं त्रिपुटी भवति। तत्रापि विशिष्य क्रियायां त्रिपुटी भवत्येव। तथा च तत्र प्रयोजनम् अनन्तरं विषयः उभयमपि अथवा कर्म एतदुभयमपि एकं भवितुं नार्हति। तथा च ब्रह्मवित् किं प्राप्नोति इति चेत् ब्रह्म प्राप्नोति। तर्हि ब्रह्मवेदनस्य कर्म किम् इति चेत् ब्रह्म, फलमपि ब्रह्म। तर्हि अनयोः कर्मकर्तृविरोधः इति अन्यत्र सर्वत्रापि आक्षेप्तुं शक्येत। अत्र तु तथा न शक्यते इति शास्त्रेषु निराकरणं कृतमस्ति। तथा च कर्मकर्तृविरोधः नास्ति अत्र, अन्यत्र तु भवति। अतः अत्र ज्ञानरूपत्वात्, अस्याः प्राप्तेः ज्ञानरूपत्वात् यज्ञायते तदेव प्राप्यते इति नियमः। इति पूर्वमुक्तम्। स यो ह वै तत्परमं ब्रह्मवेद ब्रह्मैव भवति इति श्रुत्यन्तरप्रदर्शनपुरस्सरमपि इदं समर्थितम्। अधुना आप्नोति इति पदस्य विवेचनं कर्तव्यमस्ति। ब्रह्मविद् आप्नोति परम् इत्यस्ति ब्राह्मणवाक्यं। तत्र आप्नोति इत्युक्ते प्राप्नोति इत्यर्थः। इयं कथं प्राप्तिः सम्भवति ब्रह्मणः इति शङ्का क्रियते। ननु सर्वगतं सर्वस्य आत्मभूतं ब्रह्म वक्ष्यति। अग्रे तत्र आनन्त्यादि सत्यं ज्ञानमनन्तं ब्रह्म इति अग्रे एव वर्तते। तत्र अनन्तशब्देन किं प्रतिपाद्यते? अपरिच्छिन्नं ब्रह्म प्रतिपाद्यते। तर्हि अपरिच्छिन्नं नाम कोऽर्थः? देशतः कालतः वस्तुतः अपरिच्छिन्नम् इत्यर्थः। परिच्छिन्नत्वं त्रेधा भवति: देशतः परिच्छिन्नत्वं, कालतः परिच्छिन्नत्वं, वस्तुतः परिच्छिन्नत्वं चेति। इदञ्च ब्रह्म त्रिविधपरिच्छेदशून्यम् इत्यस्य कः आशयः? सर्वव्यापकः इत्याशयः। तर्हि सर्वगतं तत् आकाशवत् सर्वगतश्च नित्यः इति श्रुत्यन्तरे श्रूयते। एतादृशस्य सर्वगतस्य ब्रह्मणः उपदेशः खलु अत्र क्रियते। सर्वगतं सर्वस्य आत्मभूतं, सर्वगतं सर्वत्र विद्यमानं तावदेव न, अपि तु सर्वस्य स्वरूपभूतं भवति। आत्मभूतं नाम स्वरूपमस्ति, अर्थात् स्वरूपात् अभिन्नमस्ति। तादृशं खलु ब्रह्म अत्र वक्ष्यते अग्रे। तर्हि तद् ब्रह्म यदि सर्वव्यापकं सर्वगतम् अथवा सर्वस्य आत्मरूपम्, आत्मना अभिन्नं तत्, तर्हि कथमिदं प्राप्यते इत्युच्यते। कुतः? तत्र लोके कथमस्ति? यदप्राप्तं तदेव प्राप्यते इत्युच्यते। अप्राप्तस्य खलु प्राप्तिः सम्भवति। यथा रामः ग्रामं गच्छति इति वाक्यम्। तत्र रामेण ग्रामः एतावता न प्राप्तः, अतः अप्राप्तमुद्दिश्य इतः परं प्राप्यते इत्युच्यते। तर्हि अधुना प्राप्तिः यदि सम्भवेत्, तस्य अधुना अप्राप्तिरपि भवेत्। अप्राप्तस्यैव प्राप्तिः सम्भवति, न तु प्राप्तस्य। प्रकृते किं जातमस्ति? ब्रह्म सर्वेषामपि स्वरूपभूतमित्यतः स्वरूपञ्च सर्वदा आप्तमेव भवति। अतः आप्तस्यैव कुतः पुनः प्राप्तिः इति उच्यते? तदेव उच्यते अतो नाप्यम्। अर्थः यत् सर्वव्यापकम् अथवा यत् सर्वगतं, सर्वगतत्वादेव तत्र आप्यत्वं न भवति, प्राप्यत्वं न भवति। कुतः? प्राप्तमेव तत्। आप्यत्वं कुत्र भवति? प्राप्यत्वं कुत्र भवति? अप्राप्ते ग्रामे यथा प्राप्यत्वं वर्तते, तथा अप्राप्ते विषये प्राप्यत्वं भवति। किन्तु अत्र ब्रह्म ब्रीहि वृद्धौ इति धातुना एव व्युत्पत्ति
स्वारस्येनैव ब्रह्मणः सर्वव्यापकत्वं ज्ञायते। तर्हि सर्वत्र वर्तते चेत् ब्रह्म, सर्वगतं चेत् ब्रह्म, सर्वेषाम् आत्मरूपं चेत् ब्रह्म, सर्वैः प्राप्तमेव तत्। तादृशस्य प्राप्तस्य पुनः प्राप्तिः कथं? आप्यत्वमेव नास्ति ब्रह्मणि। अतो नाप्यं कुतः व्याप्तिं वदति? प्राप्तिश्च अन्यस्य अन्येन परिच्छिन्नस्य च परिच्छिन्नेन दृष्टा। अर्थात् यः यत् प्राप्नोति सः तस्मात् भिन्नः इति एका व्याप्ति। एवमेव द्वितीया व्याप्तिर्भवति यः यत् प्राप्नोति सः तत्परिच्छिन्नः इत्यपि ज्ञायते। तथा च परिच्छिन्नस्यैव परिच्छिन्ने नाम उभयोरपि परिच्छिन्नत्वम् अपेक्षितं। यः प्राप्तिकर्ता यच्च प्राप्यं तयोरुभयोरपि परिच्छिन्नत्वम् अपेक्षते। अत्र तु ब्रह्मणः परिच्छिन्नत्वं नास्ति इति बहुद्भिर्वक्ष्यते अग्रे अनन्तशब्देन। तर्हि कथं प्राप्यं भवति ब्रह्म? द्वितीया व्याप्तिरस्ति अन्यस्य अन्येन प्राप्ति। अर्थात् यो यम् अथवा यो यत् प्राप्नोति सः तस्मात् भिन्नः। रामः ग्रामं प्राप्नोति, गमनक्रियया रामः ग्रामं प्राप्नोति इत्यस्य कः आशयः? रामः ग्रामात् भिन्नः। तथा च रामः रामं प्राप्नोति इति तु न भवति। प्राप्तत्वादेव, तस्य आत्मस्वरूपत्वादेव रामः रामान् न भिद्यते। अतः रामेण रामः न प्राप्यते। तर्हि ययोर्मध्ये भेदः, ययोश्च परिच्छिन्नत्वं, तयोरेव मध्ये प्राप्तिरूपफलं सम्भवति। अत्र तु ब्रह्मैव ब्रह्मज्ञानी ब्रह्म प्राप्नोति इत्युक्ते ब्रह्म प्राप्तिर्नाम स्वस्वरूपप्राप्तिरेव। तर्हि स्वस्वरूपं चेत् तदिदानीं प्राप्तमेव इत्यतः कथं प्राप्यम् इत्युच्यते ब्रह्म इत्यर्थः। अतः नाप्यं प्राप्तिश्च अन्यस्य अन्येन परिच्छिन्नस्य च परिच्छिन्नेन द्रष्टा। अपरिच्छिन्नं सर्वात्मकं च ब्रह्म। अपरिच्छिन्नम् अर्थात् पूर्वोक्त उदाहरण विलक्षणं वर्तते ब्रह्म। पूर्वोक्त उदाहरणं ग्रामप्राप्ति। यथा ग्रामः परिच्छिन्नः न तथा ब्रह्म परिच्छिन्नम्। अपरिच्छिन्नं सर्वात्मकं च ब्रह्म, सर्वात्मकं च वर्तते अर्थात् सर्वेषाम् आत्मभूतं च वर्तते। आत्मभूतं चेत् स्वात्मना भिन्नं न भवति। यदि स्वात्मनः भिन्नं न तर्हि भेदः नास्ति इत्यर्थः। भेदाभावे प्राप्तिरूपफलं कथं सम्भवति? तर्हि अपरिच्छिन्नं सर्वात्मकं च ब्रह्म इत्यतः परिच्छिन्नवत् अनात्मवच्च तस्य आप्तिः अनुपपन्ना। अर्थात् परिच्छिन्नवत् यथा परिच्छिन्नम् अन्यत् परिच्छिन्नं प्राप्नोति तद्वत् अत्र आप्तिः नोपपद्यते। एवमेव अनात्मवच्च यथा अनात्मपदार्थः केनचित् प्राप्यते। प्राप्यं सर्वमपि अनात्मपदार्थः लोके। तद्वत् अनात्मपदार्थवत् ब्रह्म प्राप्यते इति वक्तुं न शक्यते। यदि ब्रह्म प्राप्यते इत्युच्यते तर्हि तस्य अनात्मत्वप्रसङ्गः स्यात्। अनात्मत्वप्रसङ्गो नाम आत्मभिन्नत्वम् इत्यर्थः। स्वात्मभिन्नत्वं ब्रह्मणि वर्तते इति वक्तव्यं भवति यदि ब्रह्म प्राप्यते इत्युच्यते। अतः अपरिच्छिन्नं सर्वात्मकं च ब्रह्म इत्यतः परिच्छिन्नवत् अनात्मवच्च तस्य आप्तिः अनुपपन्ना। नायं दोषः इति यदा इदानीं शङ्का कृता अनुपपन्ना इति तदानीं सिद्धान्तिना उच्यते नायं दोषः, अयं दोषो नास्ति। अर्थात् ब्रह्मणि प्राप्यत्वं नास्ति, ब्रह्म न प्राप्यम् इति आक्षेपस्य अवसरो नास्ति इत्युच्यते। नायं दोषः कथमिति सः तत्र अनुपपत्तेः अदोषत्वं कथम् इत्यर्थः। मया अनुपपत्तिः प्रदर्शिता, अप्राप्तस्य प्राप्तिः परिच्छिन्नस्य परिच्छिन्नेन प्राप्तिः इति। सा अनुपपत्तिः कथं निवार्यते इति प्रश्नस्य आशयः। कथमिति प्रश्नस्य आशयः। तदानीम् उच्यते दर्शनादर्शनापेक्षत्वात् ब्रह्मणः आप्त्यनाप्त्योः
दर्शन अदर्शन अपेक्षत्वात् ब्रह्मणः आप्ति अनाप्त्योः ब्रह्मणः आप्त्यनाप्त्योः दर्शन अदर्शन अपेक्षत्वात् अर्थः दर्शन निमित्त आप्तिः अदर्शन निमित्त दर्शन निमित्त प्राप्तिः अदर्शन निमित्त अनाप्तिः अत्र उच्यते न तु भवद्भिः पूर्वोक्तं यद् उदाहरणं प्रदर्शितं तादृशं न उच्यते अत्र किञ्चित् आप्तिः अनाप्तिः किञ्चित् भिन्ना वर्तते कथं दर्शनात् दर्शनापेक्षित दर्शनापेक्षा आप्तिः अदर्शनापेक्षा अनाप्तिः इत्यर्थः नाम या मुख्य अवाप्तिः या मुख्या आप्तिः भवद्भिः आक्षिप्ता तादृश मुख्या आप्तिः अत्र नोच्यते अदर्शनं नाम अज्ञान जनितम् इत्यर्थः अज्ञानजनिता अप्राप्तिः ज्ञानजनिता प्राप्तिः तत्र प्रथमं अदर्शननिमित्त अप्राप्तिं ब्रह्मणः प्रथमं साधयति परमार्थतः ब्रह्मस्वरूपस्यापि सतः अस्य जीवस्य भूतमात्राकृत बाह्यपरिच्छिन्न अन्नमयाद्यात्मदर्शिनः तदासक्तचेतसः प्रकृतसंख्यापूरणस्य आत्मनः अव्यवहितस्यापि बाह्यसंख्येयविषयासक्तचित्ततया स्वरूप अभावदर्शनवत् परमार्थ ब्रह्मस्वरूप अभावदर्शनलक्षणया अविद्यया अन्नमयादीन् बाह्यान् अनात्मनः आत्मत्वेन प्रतिपन्नत्वात् अन्नमयादि अनात्मभ्यः न अन्यः अहमस्मीति अभिमन्यते इदानीम् अनाप्तिः कथं ब्रह्मणः इति प्रथमं वक्तव्यम् आत्म अदर्शननिमित्त अप्राप्तिः इति पूर्वमुक्तम् अतः तादृश अनाप्तिः कथम् आत्मनः इति इदानीं प्रदर्श्यते परमार्थतः ब्रह्मस्वरूपस्यापि नाम आत्मा परमार्थतः पारमार्थिकावस्थायाम् आत्मा ब्रह्मैव अनयोः भेदः नास्ति परमार्थतः ब्रह्मस्वरूपस्यापि सतः जीवस्य जीवः तत्र पारमार्थिकरूपेण ब्रह्मैव तयोः कोऽपि भेदः नास्ति पारमार्थिक अवस्थायां तर्हि परमार्थतः ब्रह्मस्वरूपस्यापि सतः अस्य जीवस्य भूतमात्राकृत बाह्यपरिच्छिन्न अन्नमयादि आत्मदर्शिनः भूतमात्राकृत बाह्यपरिच्छिन्न तत्र पञ्चतन्मात्रैः सूक्ष्मभूतैः स्थूलभूतानि उत्पद्यन्ते तत्र प्रकृतितः तत्र मायायां प्रतिबिम्बितचैतन्यम् ईश्वरः अविद्यायां प्रतिबिम्बितचैतन्यं जीवः तादृश मायाविशिष्ट ईश्वरेण पञ्चतन्मात्राणि उत्पद्यन्ते शब्दतन्मात्रं स्पर्शतन्मात्रं रूपतन्मात्रं रसतन्मात्रं गन्धतन्मात्रं चेति किन्तु एतेषां भोग्य सूक्ष्मरूपत्वात् एतैः प्रथमं तत्र दश इन्द्रियाणि उत्पद्यन्ते पञ्चभूतानां सत्त्वांशेन पृथक् पृथक् चक्षुरादि ज्ञानेन्द्रियाणि पञ्च उत्पद्यन्ते अनन्तरं रजोंशेन पृथक् पृथक् कर्मेन्द्रियाणि उत्पद्यन्ते अनन्तरं सत्त्वांशेन एतेषां पञ्चभूतानां सत्त्वांशेन मिलिततया अन्तःकरणम् उत्पद्यते अत्र पञ्चतन्मात्रेभ्यः पञ्चभूतानि उत्पद्यन्ते अर्थात् सूक्ष्मभूतान्येव पञ्चतन्मात्राणि इत्युच्यन्ते तेषां पञ्चीकरणम् अनन्तरं भवति पञ्चीकरणं नाम तत्र समर्थं विभज्य भूतानि पृथक् समर्थं विभज्य तत्र प्रथमार्धे तावत् पुनः विभागचतुष्टयं कृत्वा तदानीं 1/8 अंशः भवति तत्र एकैकम् अंशम् इतरभूतेषु मिश्रणं कृत्वा सर्वेषु भूतेषु सर्वेषां भूतानाम् अंशस्य प्राप्तिः यथा भवति तथा क्रियते तदेव अपञ्चात्मकं पञ्चात्मकं सम्पद्यमानं करोति इति पञ्चीकरणम् इदानीं स्थूलत्वं प्राप्यते पञ्चभूतेषु ईदृशस्थूलत्वप्राप्त्यनन्तरमेव जीवैः एतानि पञ्चभूतानि उपभोक्तुं शक्यन्ते अतः
तद्भोगाय पुनर्भोग्य भोगायतन जन्मने पंचीकरोति भगवान् प्रत्येकं व्यदादिकम् इति पंचदश्यामस्ति। जीवानां भोग्यत्व संपादनाय पंचभूतेषु स्थूलत्व संपादनाय च पंचीकरणं क्रियते। एतादृश पंचीकृत पंचभूतैः अत्र जीवस्य भूतमात्राकृत बाह्यपरिच्छिन्न अन्नमयादि न केवलं पंचीकृतम् अपितु अपंचीकृतभूतैरपि केचन अंशा अवयवाः उत्पद्यन्ते। सूक्ष्मशरीरं तत्र अपंचीकृतभूतैरुत्पन्नम्, स्थूलशरीरं तावत् पंचीकृतभूतैरुत्पन्नम्। अतः पंचीकृत अपंचीकृतभूतांशैः कृता ये आत्मस्वरूपापेक्षया बाह्या, अर्थात् भूतमात्राकृत बाह्य परिच्छिन्न अन्नमयादि कोशाः इत्यर्थः। अर्थात् तत्र एकेन वाक्येन वक्तव्यं प्रथमं चेत् पंचकोशेषु आत्मत्वबुद्धिम् आवहति जीवः, अतः अनात्मभूतेषु पंचकोशेषु आत्मत्वभ्रान्तिः तस्य वर्तते इति कृत्वा तादृशभ्रान्तिजनित अप्राप्तिः अत्र वर्तते ब्रह्मणः। ब्रह्मस्वरूपं चेदपि जीवस्य सः जीवः इदानीं न जानाति यदहं ब्रह्मास्मीति। तदर्थं किं कारणम् इति चेत् अन्नमयादिकोशेषु आत्मत्वभ्रमः एव तस्य ब्रह्मणः आत्मस्वरूपत्वेपि अप्राप्त्यर्थं कारणं भवति। तर्हि तत्र उच्यते, तदेव विव्रियते, परमार्थतः ब्रह्मस्वरूपस्यापि सतः वस्तुतः ब्रह्मस्वरूपमेव स्वरूप एव जीवः, तथापि भूतमात्राकृत बाह्यपरिच्छिन्न अन्नमयादि आत्मदर्शिनः इत्युक्ते वस्तुतः ते आत्मापेक्षया बाह्याः अन्नमयादयः। अन्नमय प्राणमय मनोमय विज्ञानमय आनन्दमयाश्चेति तत्र पंचकोशाः, एते कोशाः ब्रह्मापेक्षया बहिर्भूताः, अतः भूतमात्राकृत बाह्य इत्युक्तम्। अनन्तरं परिच्छिन्न इत्यपि विशेषणं। तर्हि बाह्याः अपि सन्ति अन्नमयादयः, परिच्छिन्नाः अपि वर्तन्ते। अर्थात् देशतः कालतः वस्तुतः परिच्छिन्नत्वम् एतेषां पंचकोशानां वर्तते। अतः परिच्छिन्न अन्नमयादि, अन्नमयादि नाम पूर्वोक्त पंचकोशाः, अन्नमयादि आत्मदर्शिनः, अर्थात् अन्नमयादिषु यः आत्मत्वभावमावहति सः अन्नमयाद्यात्मदर्शी वर्तते। नाम अन्नमयाद्येव अहमस्मि, अन्नमय एव अहमस्मि, प्राणमय एव अहमस्मि, मनोमय एव अहमस्मि इति एतेषु अन्नमयादिषु भ्रान्तिं यः आप्तवान् अस्ति तस्य तदासक्तचेतसः नाम तेषु पंचकोशेषु आसक्तं चेतः यस्य सः तदासक्तचेताः तस्य तदासक्तचेतसः इत्युक्ते स्वात्मरूप आत्मनः भिन्नेषु पंचकोशेषु अहम् एते कोशाः नाम अन्नमयः अहमस्मि, प्राणमयः अहमस्मीति आत्मत्वेन यः अध्यासं प्राप्नोति तदासक्तचेतसः तेषु तत्र आसक्तं चेतः यस्य तस्य वस्तुतः अत्र आसक्तिर्नाम कोशाभिमानः अपि च कोशाभिमाननिमित्त तत्र सुखदुःखादिकं यद् भवति तद्वत्वम् उच्यते अत्र। अर्थात् पंचकोशेषु अध्यासः, आत्मनः अध्यासः अपि च पंचकोशानाम् आत्मनि अध्यासः, एतेन किं भवति, पंचकोशेषु आत्मत्वबुद्धिरेव न, अपि च पंचकोशेषु जायमान अथवा पंचकोशादिनिमित्त दुःखादिकं यद्भवति तद्वत्वमपि भवति। नाम तेन साकं सम्बन्धोऽपि आत्मनः घटते। तथा च सः वदति अन्नमयादिकोशेषु यदा दुःखं वर्तते तादृशं दुःखं सः आत्मनि अध्यस्यति, आत्मनि अध्यस्य अहं दुःखी इति व्यवहरति। तथा च अत्र अहं दुःखी इति व्यवहर्तुं यत् कारणीभूतं वर्तते यः अध्यासः, तथा च तादृश अभिमान एव अत्र आसक्तिशब्देन कथितम्। परिच्छिन्न अन्नमयादि आत्मदर्शिनः तदासक्तचेतसः प्रकृतसंख्यापूरणस्य आत्मनः अव्यवहितस्यापि
बाह्यसङ्ख्येयविषयासक्तचित्ततया स्वरूपाभावदर्शनवत्। अर्थात् एकः दृष्टान्तः उच्यते। अत्र का आशंका इति चेत् मध्ये यदि ब्रह्म आत्मस्वरूपमेव तर्हि आत्मस्वरूपेपि एवं रीत्या अप्राप्तिः भवितुमर्हति वा इति प्रश्नः। तदानीम् एकः दृष्टान्तः उच्यते। प्रकृतसङ्ख्यापूरणस्य इत्यनेन तत्र 10 शिष्याः सन्ति। तत्र गुरुं मिलित्वा 10, 9 शिष्याः एकः गुरु मिलित्वा गच्छन्ति। तदानीं नदी आयाति। तत्र नद्याः तरणं कर्तव्यं। तरणं च कृतं। पूर्वं तैः गणना कृता आसीत्, 10 जनाः आसन्। इदानीं तावत् पुनः गणनां कर्तुं वदति गुरुः। तदानीं नाम नद्याः तरणानन्तरं पुनः गणनां यदा कुरुते कश्चन, तदानीं सः स्वात्मानं विहाय अन्येषामेव गणनां करोति। तथा च 9 जनाः एव प्राप्यन्ते तेन। पुनः पुनः गणनां करोति, तथापि 9 जनाः एव विद्यन्ते इति भ्रान्तिं प्राप्नोति। कुतः? यतः सः स्वात्मानं सः न गणितवान्। अतः अन्यान् सर्वानपि गणितवान्, स्वात्मानं न गणितवान् इति कृत्वा केवलं 9 जनाः एव प्राप्यन्ते तेन। तदानीं वदति दशमं न जानामि इति वदति। किञ्च दशमो नष्टः इत्यपि वदति। कश्चन अत्र न दृश्यते, कश्चन नष्टः इति वदति। एवं यदा कोलाहलः जातः, सर्वदा स्वात्मानं विहाय एव गणना कृता तैः। तदानीं कश्चन तत्र पथिकः आगतः, आगत्य पृच्छति किं जायमानमस्ति इति। तदानीं तैरुक्तम् एवं रीत्या एकः अत्र न दृश्यते, 9 जनाः एव दृश्यन्ते, कः नष्टः इति न ज्ञायते इति। तदानीं सः मनसि एव गणनां कृत्वा सर्वे सन्ति अत्र 10 जनाः इति मत्वा एकैकस्य शिरसः उपरि दण्डेन ताडनं कुर्वन् सः अग्रे गच्छति। तदानीं सर्वे गणनां कुर्युः। 1, 2, 3, 4, 5 इत्येवं रूपेण। तदानीम् अन्ते यः गणनां कृतवान् आसीत् तस्य पर्यायः आगतः। तदुपरि तस्य शिरसः उपरि यदा ताडनं कृतं, तदानीं दशमः प्राप्तः। तदानीं सः वदति अयमेव दशमः, त्वमेव दशमोऽसि, दशमस्त्वमसि इति सः वदति। दशमस्त्वमसि नाम त्वमेव दशमः असि इत्यर्थः। तत् शब्दं श्रुत्वा दशमः यः नष्टः इति, यस्य विषये नष्टत्वविषयकभ्रान्तिरासीत्, स इदानीं प्राप्तः इत्युच्यते। दशमस्त्वमसि इत्यनेन अहमेव दशमोऽस्मि, इदानीम् अहं दशमं जानामि, दशमः प्राप्तः इति वदति। इति तत्र प्रकृतसङ्ख्यापूरणम् इति शब्दस्य दृष्टान्तः। तर्हि प्रकृतसङ्ख्यापूरणस्य इत्यस्य कोऽर्थः? 10 जनाः वर्तन्ते, तत्र अपेक्षित 10 संख्या पूरणीया वर्तते। तादृशप्रकृतसङ्ख्या 10 संख्या, 10 संख्यापूरणस्य आत्मनः 10 संख्या मया पूर्यते। यतः अत्र 9 जनाः एव आसन्, इदानीं मया 10 संख्या पूरिता, अतः अहमेव दशमः। तादृशस्य आत्मनः अव्यवहितस्यापि, अर्थात् एतावत्पर्यन्तमपि यदा 9 जनाः एव गणिताः, तदानीमपि अहम् अत्रैव अस्मि, आसं च अव्यवहिततया, तत्र व्यवधानं नासीत्। तथापि अव्यवहितस्यापि बाह्यसङ्ख्येयविषयासक्तचित्ततया, अर्थात् यः गणनां कृतवान्, गणनाकरणसमये सः बाह्यसङ्ख्येयविषयासक्तचित्तः आसीत्। नाम 9 जनानां गणनां कुर्वन् आसीत्, तदानीं तत्रैव तस्य मनः आसीत्। अर्थात् जनेष्वेव तस्य मनः आसक्तम् आसीत्। अतः बाह्यसङ्ख्येयविषयक, अर्थात् 9 जनाः ये वर्तन्ते ते बाह्यसङ्ख्येयविषयाः। तादृशबाह्यसङ्ख्येयविषयासक्तचित्ततया
तत्रैव तस्य मनः सः आसक्तिरासीत्, तस्य चित्तं लग्नमासीदित्यतः स्वरूप अभावदर्शनवत् यथा दशमस्य स्वस्वरूप अभावदर्शनं जातम्, अर्थात् स्वस्य गणना एव तेन न कृता, अतः अतः सः स्वात्मानं न ज्ञातवान्, दशमत्वेन स्वात्मानं न ज्ञातवान्। तथा च किं जातं, स्वरूपाभावदर्शनं जातं तस्य, यद्यपि स्वस्वरूपं तत्, तथापि स्वरूपेपि भ्रान्तिः अप्राप्तिरूपभ्रान्तिः भवितुमर्हति इत्यत्र इदं प्रसिद्धम् उदाहरणम्। तथा च पुनः पठ्यतां, प्रकृतसङ्ख्यापूरणस्य आत्मनः अव्यवहितस्यापि बाह्यसङ्ख्येयविषयासक्तचित्ततया, विषय नाम तत्र नवजनाः ये वर्तन्ते तेष्वासक्तचित्ततया स्वरूपाभावदर्शनवत् स्वस्वरूपस्यैव अभावं सः परिगणितवान्, अभावं चिन्तितवान्। अतः तद्वत् यथा तत्र उदाहरणे स्वात्मानं विहाय सः अन्येषामेव गणनां कृतवान्, तद्वदेव अत्रापि परमार्थब्रह्मस्वरूप अभावदर्शनलक्षणया, परमार्थब्रह्मस्वरूपम् अर्थात् पारमार्थिकं यद् ब्रह्मस्वरूपम् आत्मनः, नाम आत्मा ब्रह्मैव वर्तते इति ज्ञानमेव परमार्थब्रह्मस्वरूपज्ञानम्। अस्य ज्ञानस्य अभावश्चेत् परमार्थब्रह्मस्वरूपाभावः अथवा स्वरूपज्ञानाभावः इति भवति। तथा च परमार्थं ब्रह्मस्वरूपं नास्ति इति अभावदर्शनं सर्वेषां वर्तते, जीवानां सर्वेषाम् अस्ति, ब्रह्म नास्ति, ब्रह्म न जानामि इति अभान आवरणं वर्तते सर्वेषाम्, अथवा भानं न भवति, ब्रह्म नास्ति इति विपर्ययः, ब्रह्म न भासते, ब्रह्म न भाति इति अभानम्। एतदुभयमपि तत्र सर्वेषां वर्तते ब्रह्मविषये। तथा च ब्रह्म वर्तते चेदपि, ब्रह्म आत्मस्वरूपादभिन्नं चेदपि ब्रह्म नास्ति, ब्रह्म न ज्ञायते इति व्यवहारः सर्वेषां वर्तते। अतः तथा च परमार्थ ब्रह्मस्वरूप अभावदर्शनलक्षणया अविद्यया, यमेव अविद्या इत्युच्यते। अर्थात् तत्र ग्रहणाभावो वर्तते, आत्मनः ब्रह्मत्वेन रूपेण ग्रहणाभावो वर्तते, तदेव अत्र अविद्या, दर्शनलक्षणया अविद्यया। तथा च तादृश आत्मत्वेन ब्रह्मत्वेन आत्मनः अग्रहणं वर्तते, तादृश अग्रहणरूपया अविद्यया, अग्रहणं नाम अज्ञानमित्यर्थः, न गृहीतमित्यर्थः। यदि न गृह्यते तदग्रहणं भवति, तर्हि सः आत्मानं ब्रह्मत्वेन, नाम अहं ब्रह्मास्मीति न चिन्तितवान्, ब्रह्म अस्ति इत्यपि न जानाति, तद्ब्रह्म अहमस्मीत्यपि न जानाति। अतः ब्रह्मणः अस्तित्वविषयकज्ञानमपि नास्ति, ब्रह्मणः अनन्यत्वेन ज्ञानमपि नास्ति इत्यतः अविद्यया अन्नमयादि, तर्हि एतादृश अविद्यया, नाम तत्र आत्मभावग्रहणरूप विद्या नास्ति, अतः तादृश अग्रहणरूप अविद्यया किं भवति, अन्नमयादीन् बाह्यान् अनात्मनः आत्मत्वेन प्रतिपन्नत्वात्। तथा च बाह्यासक्तमनाः इति पूर्वम् उदाहरणे दृष्टम्, बाह्यविषयासक्तमनाः इति। तथा च अत्र बाह्याः के, आत्मनः स्वरूपात् भिन्नाः अन्नमयादिकोशाः। तर्हि बाह्यान् अनात्मनः आत्मत्वेन, वस्तुतः ते अनात्मपदार्थाः, तथापि तत्र आत्मत्वेन प्रतिपत्तिः सर्वेषां वर्तते। अहं स्थूलः, अहं कृशः, एवं खलु, एतादृशरूपेण तत्र स्थूलशरीरं, स्थूलशरीरस्य धर्माः, सूक्ष्मशरीरं, सूक्ष्मशरीरस्य धर्मः इत्येवं रूपेण शरीर इन्द्रियादीनां तेषां धर्माणाञ्च आरोपः आत्मनि भवति। तदारोपेण अथवा तस्य आरोपं कृत्वा तदेव आत्मत्वेन मनुते। अतः बाह्यान् अनात्मनः आत्मत्वेन प्रतिपन्नत्वात् अन्नमयादि अनात्मभ्यः न अन्यो अहमस्मीति अभिमन्यते।
अत्र कश्चन अभिमानो भवति। कीदृश अभिमानः इति चेत् अन्नमयादि अनात्मभ्यः न अन्यो अहमस्मीति। अर्थात् अन्नमयादयः वस्तुतः आत्मनः भिन्नाः। तादृश आत्मनः भेदः वर्तते चेदपि तेषु आत्मभिन्नेषु अहं न भिन्नः, एतेभ्यः न भिन्नः इति तादात्म्यविभ्रमो भवति। अर्थात् अहमेव अन्नमयः अहमेव, अथवा इदं शरीरम् अहमेव, अहं गच्छामि इत्येवं रूपेण तादात्म्यविभ्रमो भवति। अतः अनात्मभ्यः अन्नमयादिभ्यः न अन्यो अहमस्मि इति अभिमन्यते। अन्यः न अहमस्मि, अर्थात् एते कोशाः एव अहमस्मि, एतेभ्यः कोशेभ्यः अहं न भिन्नः इति अभिमन्यते आत्मानम्। अत एव एतादृश अज्ञानम् अर्थात् अविद्या अग्रहणरूपम् अज्ञानं तत्र वर्तते। अतः ब्रह्म स्वात्मरूपं चेदपि तस्य आत्मत्वेन ग्रहणं नास्ति इत्यतः स्वरूपं चेदपि तत्र अग्रहणरूप अज्ञानं भवितुमर्हति, अध्यासः भवितुमर्हति इति अभिमन्यते इति प्रदर्शितम्। तथा च एवं अविद्यया आत्मभूतमपि ब्रह्म अनाप्तं स्यात्। इदानीं तु ब्रह्मणः अनाप्तिः ज्ञाता। एवं रूपेण बाह्यासक्तचित्ततया सः स्वात्मरूपस्यापि ब्रह्मणः अविद्याकारणात् एवं अविद्यया आत्मभूतमपि ब्रह्म अनाप्तं भवति। कोऽर्थः? मुख्य अनाप्तिर्न, आप्तं चेदपि अग्रहणरूपात् अनाप्ति अथवा अग्रहणनिमित्त अनाप्ति। तदेव तत्र उक्तं पूर्वं, दर्शनादर्शनापेक्षत्वात् ब्रह्मणः आप्ति अनाप्त्योः इति। नाम दर्शननिमित्त आप्तिः, अदर्शननिमित्त अनाप्तिः। तथा च अत्र प्रथमं किं प्रदर्शितं? ब्रह्मणि कथम् अदर्शननिमित्त अनाप्तिर्वर्तते इति प्रदर्शितम्। इदानीं ब्रह्म प्राप्तमपि अप्राप्तमिव जातम्, अत एव इदानीं तस्य प्राप्तिरपि भवितुमर्हति। तर्हि उभयमपि गौणमेव, न तु मुख्यं। मुख्यप्राप्तिर्न, यथा ग्रामः न प्राप्तः अप्राप्तस्य प्राप्तिरिति न अत्र, अपि तु प्राप्तस्यैव प्राप्तत्वेन अविज्ञायमानत्वात् या आपतिता तस्याः अप्राप्तेः निवारणं क्रियते अनेन ज्ञानेन। अतः अदर्शननिमित्त अवाप्तिः दर्शनेन प्राप्तमिव भवति। अतः अवाप्तिः दर्शनेन दूरीकृता भवति, तदानीं अप्राप्तं प्राप्तमिव भवति। एवं अविद्यया आत्मभूतमपि ब्रह्म अनाप्तं स्यात्। तस्य एवं अविद्या अनाप्त ब्रह्मस्वरूपस्य प्रकृतसंख्यापूरणस्य आत्मनः अविद्यया अनाप्तस्य सतः केनचित् स्मारितस्य पुनः तस्यैव विद्यया आप्तिः यथा तथा श्रुत्युपदिष्टस्य सर्वात्मब्रह्मणः आत्मत्वदर्शनेन विद्यया तदाप्तिः उपपद्यते। तर्हि इदानीम् अविद्यानिमित्त अनाप्तिः उपदर्शिता, इदानीं विद्यानिमित्त प्राप्तिः प्रदर्शनीया वर्तते। एवं अविद्यया अनात्मभूतमपि ब्रह्म आप्तं भवति इत्युक्त्वा तस्यैवं अविद्यया अनाप्तब्रह्मस्वरूपस्य तस्यैवं नाम तत्र यस्य एवं रूपेण अग्रहणनिमित्त अनाप्तिर्वर्तते आत्मविषये तस्य अविद्यया अनाप्त ब्रह्मस्वरूपस्य ब्रह्म न आप्तं ब्रह्म अहं न इत्येव सर्वेषां विपरीतज्ञानं वर्तते। तर्हि अयमेव विपर्ययः इत्युच्यते। आदौ ब्रह्म न जानामि इति आवरणम्, अज्ञानस्य आवरणशक्तिः विक्षेपशक्तिरिति शक्तिद्वयमस्ति। आवरणशक्तिः सर्वाणि वस्तूनि आवृणोति, तदानीं वस्तु अस्ति चेदपि तन्न ज्ञायते, अतः अस्तीति न ज्ञायते। अतः असत्त्वविषयक आवरणं सत्त्वविषयक आवरणं तद् नाम अस्ति चेदपि नास्ति इति वदति, न जानामि इति वदति। ततः परम् अविद्यमानं किञ्चित् आरोप्य व्यवहरति। इदं तु विक्षेपशक्त्या भवति। यथा शुक्तिरहितस्थले शुक्तिः तत्र वर्तते चेदपि सः शुक्तिं न जानाति, यतः शुक्तिविषयक अज्ञानं वर्तते।
तादृशशुक्तिविषयक अज्ञानेन शुक्तिः आवृता वर्तते इति कृत्वा विद्यमानामपि शुक्तिं सः न जानाति। अहं शुक्तिं न जानामि इति यद्यपि न वदति, तथापि शुक्तिविषयकज्ञानं नास्ति इत्येव अर्थः। सः बाधानन्तरं सः तदेव उदाहरति, अर्थात् यदा मया भ्रमः प्राप्तः तदानीं मया शुक्तिः न ज्ञाता आसीत् इति सः वदति। अतः तेन इदं ज्ञायते यत् यदा सः भ्रमावस्थायां भवति तदानीं तत्र विद्यमानं वस्तु न जानाति स्म इत्यस्य कः आशयः? तद्विषयक अज्ञानमासीत्, तदज्ञानेन तद्वस्तु आच्छादितमासीत्, आवृतमासीत्, इयमेव आवरणशक्तिः इत्युच्यते। अनन्तरं तद आवरणशक्त्या यद्वस्तु आच्छाद्यते तदुपरि विक्षेपशक्तेः प्रयोगः भवति। अर्थात् विक्षेपशक्त्या अविद्यमानं किञ्चित् तत्र आरोप्यते, यथा शुक्तौ रजतम् आरोप्यते अथवा रज्जौ सर्पः आरोप्यते इति। तद्वदत्र अनाप्तब्रह्मस्वरूपस्य इदानीं किम्? अज्ञानेन आवृतं वर्तते, ग्रहणं नास्ति, अतः तादृश अग्रहणरूप अविद्यया तत्र आप्तमपि अनाप्तमिव भवति ब्रह्म। तादृश अनाप्तब्रह्मस्वरूपस्य प्रकृतसङ्ख्यापूरणस्य, प्रकृतसङ्ख्यापूरणं नाम यथा पूर्वं प्रकृतायाः दशसङ्ख्यायाः पूरणे समर्थस्य आत्मनः स्वस्य देवदत्तस्य, नाम ये शिष्याः सन्ति तेषु अन्यतमः, तस्य सन्निकृष्टस्यापि स्वापेक्षया ये बाह्याः आसन् नवजनाः, तेष्वेव आसक्तचित्ततया सः स्वात्मानमेव न परिगणितवान्। तद्वत् प्रकृतसङ्ख्यापूरणस्य आत्मनः अविद्यया अनाप्तस्य सतः तादृशात्मनि किमस्ति? इदानीम् अनाप्तत्वं वर्तते। केन? अविद्यया। अतः अविद्यया अनाप्तस्य सतः केनचित् स्मारितस्य, अर्थात् तत्त्वमसि इति गुरुणा उपदिश्यते। तथा च गुरुणा उपदिष्टः सन् सः स्वात्मानं ब्रह्मत्वेन जानाति अनुभवेन, अनन्तरं कालेन। तदर्थं तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत् समित्पाणिश्रोत्रियं ब्रह्मनिष्ठम् इति वाक्यं गुरुप्रसादनश्रुति इत्युच्यते। तथा च एतादृशस्य ब्रह्मणः ज्ञानार्थं सः गुरुमेव अभिगच्छेत् इति। स च गुरुः किम् उपदिशति? महावाक्यम् उपदिशति, तत्त्वमसि। अतः अत्र उक्तं यथा तत्र मार्गस्थशिष्याणां कृते कश्चन आगत्य दशमस्त्वमसीति उपदिष्टवान्, तादृश उपदेशेन आत्मानम् अप्राप्तत्वेन विज्ञायमानस्य आत्मा प्राप्तः इव जातः। अहमेव दशमः इति दशमस्य प्राप्तिर्जाता। तद्वत् तत्त्वमसीति महावाक्योपदेशेन अहं ब्रह्मास्मीति ब्रह्मणः अभिन्नतया तस्य आत्मसाक्षात्कारः भवति। अतः केनचित् स्मारितस्य पुनस्तस्यैव विद्यया। तर्हि इदानीं स्मारितः स तत्त्वमसीति स्मारितः, दशमस्तमसीति स्मारितः स। तादृशस्मारणस्य किं प्रयोजनं? यद् आवरणमासीत्, आत्मविषयक आवरणमासीत्, तादृश आवरणम् इदानीं विनश्यति, तेन विक्षेपोऽपि विनश्यति। इत्येवं कारणाभावे कार्याभावः, अविद्या एव नश्यति विद्यया। तथा च सा विद्या इत्युच्यते। सा विद्या कीदृशविद्या सा इति चेत् न जानामि, नाहं ब्रह्मास्मि इत्याकारक अज्ञानं यद्वर्तते तादृशम् इत्यर्थः। नाम श्रुत्युपदिष्टस्य सर्वात्मकस्य ब्रह्मणः आत्मत्वेन दर्शनं तदेव विद्या इत्यर्थः। औपनिषत्पुरुषस्य यथा उपनिषत्सु आत्मनः स्वरूपम् उपदिष्टं वर्तते, तद्वत् नाम तदनु तादृश आत्मस्वरूपं ज्ञात्वा सः आत्मानं जानाति, आत्मानम् अनुभवति, ब्रह्मत्वम् अनुभवति, तदेव विद्या इत्युच्यते। अतः श्रुत्युपदिष्टस्य सर्वात्मकस्य ब्रह्मणः आत्मत्वेन दर्शनं तदेव अत्र विद्या इत्युच्यते। केनचित् स्मारितस्य पुनस्तस्यैव विद्यया आप्तिः। इदानीम् अनाप्तमिव यदासीत् ब्रह्म तद् आप्तमिव भवति, पुनः प्राप्यते इव भवति। तथा च तत्र प्रसिद्धम् उदाहरणं दीयते
कण्ठगतचामीकरः इति। तर्हि कण्ठगतचामीकरन्याय इत्येव प्रसिद्धः। उदाहरणार्थं तत्र कण्ठे हारः वर्तते इति चिन्त्यताम्, स्वर्णहारः अस्ति, किन्तु तदज्ञात्वा कदाचित् सम्भ्रमेण कुत्रचित् गमनवेलायां सर्वत्र अन्विषति, यतः कण्ठे अस्ति इति विस्मृतवान्। तदानीं सर्वत्र अन्विषति मम हारः कुत्र गतः इति, कुत्रापि न लभ्यते। तर्हि सः वदति मम हारः नष्टः इति वदति। अनन्तरं यदा अन्यः पश्यति अथवा पत्नी वा पश्यति, भवतः कण्ठे एव अस्ति खलु अयं हारः इति यदा उच्यते, अन्येन उपदिष्टः सन् सः पुनः पश्यति, दृष्ट्वा तत् आनन्दं प्राप्नोति। कुतः? यः हारः नष्टः आसीत् सः इदानीं प्राप्तः इति वदति। वस्तुतः अत्र प्राप्तिरस्ति वा? कुतः? हारः न नष्टः, अत एव हारः न प्राप्तुं योग्यः। तथापि सः किं वदति? मया इदानीं हारः प्राप्तः खलु। तर्हि इदानीं यदि प्राप्तं तर्हि प्राप्तस्यैव पुनः प्राप्तिः कथम्? अत एव अत्र उच्यते मुख्यप्राप्तिर्यन्न अपि प्राप्तित्वव्यवहारः, प्राप्ति नाम प्राप्तित्व उपचारः, औपचारिकः प्रयोगः प्राप्यते इति। तर्हि प्राप्तस्यैव पुनः प्राप्तिः, अप्राप्तमिव जातस्य प्राप्तमिव भवति, यथा कण्ठगतचामीकरः। तथा च विद्यया औपनिषदात्मनः यत् स्वरूपं ज्ञानं वर्तते तदेव विद्या। विद्यया तया आप्तिः प्राप्तिः यथा तथा, यथा तत्र विद्यया प्राप्तिः इव भवति, तद्वत् श्रुत्युपदिष्टस्य सर्वात्मब्रह्मणः आत्मत्वदर्शनेन विद्यया। तत्र उदाहरणे यथा केनचित् स्मारितस्य पुनः दशमः अहमस्मीति ज्ञानेन सः स्वात्मानमेव प्राप्तवान्, तद्वदत्रापि श्रुत्युपदिष्टस्य सर्वात्मब्रह्मणः आत्मत्वदर्शनेन विद्यया नाम दर्शनात्मकविद्यया तदाप्तिः, तदाप्तिर्नाम तादृश आत्मस्वरूपप्राप्तिः उपपद्यत एव, एतद् उपपद्यते। अतः ब्रह्मविदाप्नोति परम् इत्यत्र या आप्तिरस्ति सा आप्तिः एवं रूपेण उपपादयितुं शक्या। तथा च अत्र आप्तिः दर्शननिमित्ता, एवमेव अनाप्तिः अदर्शननिमित्ता। तथा च दर्शनादर्शननिमित्त आप्त्यनाप्त्योः इति पूर्वमुक्तम्। इत्थं प्रथमं ब्रह्मणः अनाप्तित्वं कथम् इति प्रदर्शितम्। इदानीं ब्रह्मणः प्राप्तिः कथं भवति इत्यपि प्रदर्शितञ्च। अतः एवं रूपेण ब्रह्मवित् आप्नोति परमिति वाक्यं सङ्गच्छते इति पूर्वपक्षिणः आक्षेपः निराकृतः। अत्र यदि संशयाः सन्ति चेत् प्रष्टुमर्हन्ति। कस्यचित् यदि संशयाः सन्ति चेदत्र, यतः प्रधानघट्टः समाप्तः इति कृत्वा। नमो नमः महोदय, श्रूयते वा? श्रूयते। नान सर्वासां समस्यानां मूलम् अज्ञानमेव अस्ति इति वा? किमिति? सर्वेषां समस्यानां मूलम् अज्ञानम् एव वा? एवमेव। अतः तथा सर्वानर्थबीजभूतम् इति पूर्वमुक्तम्। सर्वेषाम् अनर्थानां बीजभूतम् अज्ञानं। तर्हि अज्ञानेन प्राप्तमपि अप्राप्तमिव भवति सर्वमपि। अत एव स इदानीम् अविद्यमानमपि आरोपयति। इति द्वयमस्ति। विद्यमानम् आच्छाद्यते अज्ञानेन, अतः विद्यमानमपि सुखम् आत्मस्वरूपभूतं सुखं न प्रकाश्यते। अनन्तरम् अविद्यमानम् आत्मनि अविद्यमानं दुःखम् अथवा अन्यत्र विद्यमानं दुःखम् आत्मनि आरोपयति। तर्हि किं जातं? विद्यमानं न जानाति, अविद्यमानम् आरोप्य व्यवहरति अहं दुःखी इति। अतः अत्र अध्यासस्य स्वरूपमुक्तं। तत्र धर्माध्यासः धर्माध्यासः इति नानाविध अध्यासाः वर्तन्ते। आत्मनि अनात्मपदार्थानाम् अध्यासः, एवमेव अनात्मपदार्थेषु आत्मनः अध्यासः इति एकविधम्। द्वितीयं एतत् धर्म्यध्यासः इत्युच्यते। पुनः धर्माध्यासः इति एकः अस्ति। तत्र आत्मनि अनात्मधर्माणाम् अध्यासः, एवमेव अनात्मनि आत्मधर्माणाम् अध्यासः, आत्मस्वरूपस्य अध्यासः
एतदेव धर्माध्यास इति कथ्यते। तत्र अहम् इत्यत्रैव अध्यासो वर्तते। चेतनाचेतनयोः अध्यासेनैव सर्वोऽपि अहमिति अभिमन्यते आत्मानं। तथा च अहमिति यदा उच्यते तदानीं शुद्धात्मरूपं नोच्यते। तथा च अहमिति शब्दे शुद्ध आत्मस्वरूपं यत् नित्यशुद्धबुद्धमुक्तस्वरूपं वर्तते उपनिषदि प्रतिपादितं तादृश आत्मतत्त्वं न प्रकाश्यते, अपि तु अंतःकरणादिषु आत्मानम् अध्यस्य स्थूलशरीरादिषु आत्मानम् अध्यस्य व्यवहरति अहम् इति। अनन्तरं गच्छामि इत्यादि इत्यादिना अनात्मधर्माणामपि आरोपं कृत्वा अहं दुःखी, अनन्तरम् अहं पश्यामि, अहं गच्छामि, तर्हि इन्द्रियधर्मान् आत्मनि आरोप्य, देहधर्मान् आत्मनि आरोप्य, अन्तःकरणधर्मान् आत्मनि आरोप्य सः व्यवहरति इत्येवं सर्वानर्थबीजभूतम् अज्ञानं वर्तते। तेनैव अज्ञानेन सः कर्म करोति, पुनः जन्मापि प्राप्नोति। अतः शरीरप्राप्त्यर्थम् इदमेव मूलकारणमस्ति। धन्यवादः महोदय। किन्तु तत् ज्ञानस्य आवरणं कः करोति? किमिति? ज्ञानस्य आवरणं केन कृतं? यदि भेदः नास्ति चेत् ज्ञानस्य आवरणं कः करोति? जडस्य न, चेतनस्य आवरणं क्रियते। सर्वदा अज्ञानं चैतन्यम् आवृणोति। अज्ञानं स्वतः अचेतनमस्ति। इदम् अचेतनम् अज्ञानं सर्वदा चैतन्यमाश्रित्य तिष्ठति। तर्हि ब्रह्मचैतन्यमाश्रित्य तिष्ठति, अतः ब्रह्म आवृणोति। एवमेव तत्र आत्मानम् आवृत्य तिष्ठति अज्ञानं। तत्र माया आवृणोति, अत्र अज्ञानम् आवृणोति। अज्ञानेन आवृतं ज्ञानं तेन मुह्यन्ति जन्तवः। एतत् सर्वं अद्वैत फिलासफी मध्ये अस्ति वा? द्वैते मध्ये भिन्नम् अस्ति वा? कुत्र? द्वैत फिलासफी मध्ये एवं नास्ति वा? तत्र एतत् सर्वमपि अद्वैतदर्शन अद्वैतदर्शनानुगुणतया एव उच्यते। अत्रापि शाङ्करभाष्यमेव पठ्यमानमस्ति। अतः इदं मनसि स्थापनीयम्। इतः परं सर्वदा अद्वैतदर्शनस्य अनुगततया एव अत्र व्याख्यानं क्रियते। अस्तु, धन्यवादः महोदय। अन्ये प्रश्नाः सन्ति वा? न सन्ति चेत् श्वः अग्रिमकक्षां स्वीकुर्मः, यतः अन्यः विषयः इदानीम् आरभ्यते। धन्यवादः आचार्य। ओम सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते, येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। धन्यवादः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।